माणिक्यमणिपूरत्रयटकम् रक्तोत्पलम् विप्रतीम् सौम्यां रत्नगणस्तरत्नचरणाम् याजे स्मराम् अम्बिकाम् अरुणाकरुणातरङ्गिताक्षीम् धृतपासाङ्कुशपुष्पबाणचापाम् अनिमादिविनावृतामयूरैः अगमित्यविभाजे भवानी याजेत्पद्मासनस्ताम् विकसितवदनाम् पद्मवक्त्रायताक्षीम् हेमापाम् पीतवस्त्राम् करुणितते हेमपद्माम् कराङ्गीम् सर्वालङ्कारसंयुक्ताम् चतुर्भगिताम् भक्तराम्नाम् भवानीम् श्रीविद्याम् शान्तमूर्तिम् सर्वभूताम् सर्वसम्पत्प्रदात्रीम् श्यामां सुयौवनां त्रिनयनां शम्भूरचन्द्राननां देवी महादेवी स्थितां भगवतीं भद्रकालीं नमोऽस्तु ते श्यामां रक्तवस्त्रां ज्वलसुनियुतां अष्टहस्तां त्रिनेत्रां शूलं वेदालखड्गं धवलसहितं वामगस्ते कपालम् अन्ये चण्डान्दुकेदाम् अभयवरयुधाम् शापदन्ताम् सुतन्त्राम् चामुण्डाम् भुवनमयहरीम् भद्रकालीम् नमामि। ॐ श्रीम् भद्रकाल्यासनाय नमः। ॐ ऐं ह्रीं श्रीठम्भं भद्रकालीमूर्तये नमः। ॐ श्रीमात्रे नमः। ॐ श्रीमहाराज्ञी नमः। ॐ श्रीमत्सिंहासनेश्वरी नमः। ॐ जगत्नीकुण्डसम्भूतायै नमः। ॐ देवकार्यसमुद्दितायै नमः। ॐ उद्यद्भानुसहस्राभायै नमः। ॐ यदद्भागसमन्वितायै नमः। ॐ रागस्वरूपासाढ्यायै नमः। ॐ रोदाकाराङ्कुशोज्ज्वलायै नमः। ॐ मनोरूपेक्षुकोदन्धायै नमः। ॐ भगितन्मातृसाजगायै नमः। ॐ निजारुणप्रभापूर्णमज्जद्ब्रह्माण्डमण्डलायै नमः। ॐ जम्बहासोगपुन्नागसौरञ्जुसद्गजायै नमः। ॐ गुरुविन्दमणिश्रेणी कनकोडीरमण्डितायै नमः। ॐ अष्टमी चन्द्रविभ्राजलिकस्थलशोभितायै नमः। ॐ मुखचन्द्रग्रहाभिषेककायै नमः। ॐ मदनस्परमाङ्गल्यकृतवर्णचल्लिकायै नमः। ॐ मदनलक्ष्मीपरिवाकशरण्येनावलोचनायै नमः। ॐ नवजम्बुकपुष्पापनासादन्तविराजितायै नमः। ॐ धारागान्धनस्कारी नासाभरणमातुरायै नमः। ॐ सर्वमण्डलीमण्डलमण्डलमण्डलायै नमः। ॐ कामेश्वरमण्डलायै नमः। ॐ भक्तराजस्य परिवारकमण्डलायै